श्रीगुरुभ्यो नमः हरि ओं गणानां त्वा गणपतिं भवामहे कविं कवीनामुपवस्त्रवस्तमं ज्येष्ठराजं ब्रह्मणस्पदानः शृण्वन्नो दिविश्चेदसादनं श्रीमन्महागणाधिपतये नमः प्रणो देवी सरस्वदेवाजयभिर्वाजनेपदे धीमामिभित्रीवदो श्रीमन्महासरस्वत्यै नमः गुरुब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुस्साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः श्रीगुरुदेवताभ्यो नमो नमः शुक्लां भरतरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये तदेव लग्नं तुलं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपदे तेऽङ्घ्रेकं स्मरामि यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयोर्भो तद्रुवामे धर्मधर्ममा स्मृते सकलकल्याणभाजनं यत्र जायते पुरुषस्तपदं नित्यं प्रजामि हरिं हरिं सर्वदा सर्वकार्येषु नास्ति तेषाममङ्गलं येषां हृदयस्थो भगवान् मङ्गलायतनं बर्हि लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवः येषामिन्देवरस्यामा हृदयस्थो जनार्दनः आपदापहत्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणे नमोस्तुते श्रीमल्लक्ष्मीनारायणाभ्यां नमः उमामहेश्वराभ्यां नमः वाणीखण्डगर्भाभ्यां नमः शचीपुरन्दराभ्यां नमः अरुन्धतीवशिष्टाभ्यां नमः श्रीसीतारामाभ्यां नमः सर्वेभ्यो ब्राह्मणेभ्यो महाजनेभ्यो नमो नमः अपवित्रः पवित्रो वा सर्वावस्थाङ्गतो वा यस्मरेत् पुण्डरीकाक्षं समाह्याभ्यन्तरस्तुतिः पुण्डरीकाक्ष पुण्डरीकाक्ष पुण्डरीकाक्षाय नमः शुभमस्त्वाजम्या केशवाज स्वाहा नारायणाय स्वाहा माधवाय स्वाहा हस्तं प्रक्षाल्य गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः शङ्करकृष्णाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः धोक्षजाय नमः नारसिंहाय नमः अर्थदाय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः ॐ श्रीं कृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमो नमः उत्तिष्ठन्तो भूतपिशाचाः एते मुबारकाः एतेषां विरोधेन ब्रह्म कर्मसमारभे ॐ भूः प्राणानाजम्या ब्रह्म भूद्भुवस्वरो मम यजमानस्य मम समस्तऋतक्षयोद्वारकाः परमेश्वरमुद्यस्य श्रीपरमेश्वरः प्रीत्यर्थं शुभाभ्यां शुभे शोभने मुहूर्ते श्रीमन्महाविष्णुपराज्ञया प्रवर्तमानस्याद्य ब्रह्मणः देवरार्थे श्वेतपराभकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बोद्वीपे भरतवर्षे भरतखण्डे शताब्धे मेरोहदक्षिणदिग्भागे श्रीशैलस्य ईशान्यप्रदेशे भगवतालये भगवत्सन्निधौ कृष्णागोदावर्योर्मध्यप्रदेशे समस्तब्राह्मण हरिहर गुरुजनसन्निधौ अस्मिन् वर्तमानेन स्वश्री परावनाम संवत्सरे उत्तरायणे गिरीश्वरतो ज्येष्ठमासे शुक्लपक्षे पौर्णम्याम् उपरि प्रतिपद्यां शुभदतो वासरः वासरस्तु शुभवासरे शुभनक्षत्रे शुभयोगे शुभकरणे एवं गणविशेषनिष्ठायाम् अस्यां शुभतिथौ अस्य श्रीमान् श्रीमतः गोत्रोद्भवस्य अस्य श्रीमान् श्रीमतः गोत्रोद्भवस्य विशिष्टगोत्रोद्भवस्य प्रतिद्दूतेर्नामधेयस्य गङ्गलगोत्रोद्भवस्य प्रकाशट्टिनामधेयस्य भाग्यलक्ष्मीनामदेवत्याः श्रीवत्सगोत्रोद्भवस्य वेङ्कटसायि नव्यानामदेवत्याः पगडिशलगोत्रोद्भवस्य श्रीहरिप्रसादनामधेयस्य भाग्यलक्ष्मीनामदेवत्याः कुमनवलगोत्रोद्भवस्य अप्पाजयरावनामधेयस्य श्रीलक्ष्मीनामदेवत्याः मन्दकुलगोत्रोद्भवस्य वरुणकुमारनामधेयस्य तरुणकुमारनामधेयस्य वदनकुलगोत्रोद्भवस्य राजूनामधेयस्य लिजट्टगोत्रोद्भवस्य वेङ्कटेश्वरनामधेयस्य वेङ्कटपद्मप्रियनामदेवत्याः अत्रेशगोत्रोद्भवस्य वेङ्कटसुब्रह्मण्यतिलकल्याणनामधेयस्य रागिपोलगोत्रोद्भवस्य धार्वीरत्नामदेवत्याः पुरपालगोत्रोद्भवस्य मुरलीचन्द्रधर सुमेधानामदेवत्याः त्रिकोणोलगोत्रोद्भवस्य अरुणराधानामधेयस्य इन्दुपदनामदेवत्याः पगिडिबालगोत्रोद्भवस्य श्रीनिवासरावनामधेयस्य सूर्यकुमारनामदेवत्याः मण्डलगोत्रोद्भवस्य श्रीनिवासरावनामधेयस्य जानकीनामदेवत्याः लिजलगोत्रोद्भवस्य भास्करनामधेयस्य माधवीनामदेवत्याः यज्ञेश्वरगोत्रोद्भवस्य वेङ्कटेश्वरनामधेयस्य कवितनामदेवत्याः श्रीवत्सगोत्रोद्भवस्य नागराजनामधेयस्य नीरजनामदेवत्याः कञ्जलगोत्रोद्भवस्य श्रीहर्षनामधेयस्य सुवर्णसगोत्रोद्भवस्य वेङ्कटेश्वरनामधेयस्य पुरबालगोत्रोद्भवस्य वेङ्कटेश्वरनामधेयस्य पवनकुमार विद्यानामदेवत्याः नागरगोत्रोद्भवस्य भगीरराजरेड्डिनामधेयस्य वरलक्ष्मीनामदेवत्याः नवश्यगोत्रोद्भवस्य जगदीश्वरनामधेयस्य नन्दगोत्रोद्भवस्य अशोककुमार रेड्डिनामधेयस्य श्रीलतानामदेवत्याः पुरबालगोत्रोद्भवस्य वासुकीनामधेयस्य पुरबालगोत्रोद्भवस्य रेश्मानामदेवत्याः नवलगोत्रोद्भवस्य वेङ्कटलिलीश्वरीनामदेवत्याः पशुनीलगोत्रोद्भवस्य वेङ्कटनरसिंहरावनामधेयस्य पुरबालगोत्रोद्भवस्य अनिरुद्धरेड्डिनामधेयस्य गुडालगोत्रोद्भवस्य चन्द्रलेखनामधेयस्य विष्णालगोत्रोद्भवस्य श्रीनिवासनामधेयस्य श्रीकमण्डलमहर्षिगोत्रोद्भवस्य श्रीनिवासनामधेयस्य निगण्डगोत्रोद्भवस्य प्रभोन्नतगोत्रोद्भवस्य वेङ्कटरमेशबाबुनामधेयस्य गौतमीनामदेवत्याः पूर्णोलगोत्रोद्भवस्य शशिकान्तनामधेयस्य गुञ्जगोत्रोद्भवस्य नारायणस्वामिनामधेयस्य नागश्रवन्तीनामदेवत्याः मुदालगोत्रोद्भवस्य महेशबाबुनामधेयस्य लक्ष्मीराज्यन्नामदेवत्याः इर्लगोत्रोद्भवस्य श्रीनिवासुरनामधेयस्य शोभाराणीनामदेवत्याः यनिगण्डगोत्रोद्भवस्य शिवानन्दकुमारनामधेयस्य सुजातनामदेवत्याः
पुष्पलतगोत्रोर्भवस्य शिवकुमार नामधेयस्य तुलसी नामदेवत्याः उमामहेश्वर नामधेयस्य पुरुबालगोत्रोर्भवस्य श्रीनिवासप्रसाद नामधेयस्य पद्मावती नामदेवत्याः कमण्डल महर्षिगोत्रोर्भवस्य श्रीनिवास नामधेयस्य नागरायण नामदेवत्याः विष्णालगोत्रोर्भवस्य श्रीनिवास नामधेयस्य पुरुबालगोत्रोर्भवस्य चन्द्रलेख नामधेयस्य प्रभोन्नतगोत्रोर्भवस्य वेङ्कटरमेश बाबु नामधेयस्य गौतमी नामदेवत्याः शिवत्सगोत्रोर्भवस्य सुनील कुमार नामधेयस्य सौज्ञ नामदेवत्याः मार्कण्डेय गोत्रोर्भवस्य गोपी नामधेयस्य लक्ष्मी नामदेवत्याः कोमनोल गोत्रोर्भवस्य कृष्णवीर नामधेयस्य माधुरी नामधेयस्य साई तेज नामदेवत्याः केलोत् चावान गोत्रोर्भवस्य अंजली नामधेयस्य जुट्नाल गोत्रोर्भवस्य प्रवीण साई नामधेयस्य वेंकटेश्वर नामधेयस्य भारद्वाज गोत्रोर्भवस्य सुभाष चंद्र बोस नामधेयस्य मारुति वेंकटरमण नामधेयस्य यमुनाल गोत्रोर्भवस्य रम्या नामधेयस्य वेदबाल ब्रह्मर्षि गोत्रोर्भवस्य नगदेश्वर नामधेयस्य चैत्र नामदेवत्याः चक्रनल गोत्रोर्भवस्य साई किरण दिव्या नामधेयस्य कृष्णा नामदेवत्याः एनेगल्ल गोत्रोर्भवस्य शेषसाई प्रसन्न नामधेयस्य जबलग्नि गोत्रोर्भवस्य पवीन कुमार नामधेयस्य इंदू नामदेवत्याः ओंटिकुम्म गोत्रोर्भवस्य वेंकट सुब्बय्य नामधेयस्य नाग सुब्बय्य नामदेवत्याः अग्निशल गोत्रोर्भवस्य नागदिव्य नामधेयस्य पुलगोल गोत्रोर्भवस्य गोपीचंद्र नामधेयस्य रमादेवी नामदेवत्याः वटपत्र गोत्रोर्भवस्य राघोबाबु नामधेयस्य शिवकुमार नामदेवत्याः येरुवा गोत्रोर्भवस्य श्रीनिवास रेड्डी नामधेयस्य रमादेवी नामदेवत्याः प्रसन्नोल गोत्रोर्भवस्य श्रीनिवास नामधेयस्य विनोद नामदेवत्याः श्रीशट्ट गोत्रोर्भवस्य गीताराम नामधेयस्य करिकेल गोत्रोर्भवस्य लतानंदिनी नामधेयस्य विशिष्ट गोत्रोर्भवस्य अनीत नामधेयस्य नागदेदिव्य नामदेवत्याः चिट्टिबाल गोत्रोर्भवस्य नरसिंह नामधेयस्य जन्नल गोत्रोर्भवस्य सुब्बारेड्डी नामधेयस्य आदिलक्ष्मी नामदेवत्याः कौंडिन्य गोत्रोर्भवस्य करुणाकर नामधेयस्य श्रीदेवी नामदेवत्याः कौंडिन्य गोत्रोर्भवस्य चन्नमल्लु सांब लक्ष्मी नामधेयस्य चन्नमल्लु नामधेयस्य सांब लक्ष्मी नामदेवत्याः काणुंगुल गोत्रोर्भवस्य नरसिंहराव नामधेयस्य नंदिनी नामदेवत्याः शुराल गोत्रोर्भवस्य यज्ञनारायण नामधेयस्य अरुण नामदेवत्याः राविहाकु गोत्रोर्भवस्य नेहरू नामधेयस्य सीतारामम्म नामधेयस्य चिट्ट गोत्रोर्भवस्य शोभानाद्रि नामधेयस्य शोभानाद्रिराव नामधेयस्य सुरोज नामदेवत्याः श्रीवत्र गोत्रोर्भवस्य शिवशंकर शर्मा नामधेयस्य दिव्य नामदेवत्याः विष्णुल गोत्रोर्भवस्य वासु नामधेयस्य साम्राज्य लक्ष्मी नामदेवत्याः यजमानस्य सहकुटुम्बस्य सभान्धवस्य सरक्षकस्य आयुष्याभिवृद्ध्यर्थं धर्मार्थकाम्य मोक्ष चतुर्विधफल पुरुषार्थ सिद्ध्यर्थं इष्टकाम्यार्थफल सिद्ध्यर्थं यजमानस्य संपूर्ण भक्ति ज्ञान वैराग्योगिदापल सिद्ध्यर्थं वंशाभिवृद्ध्यर्थं गोत्राभिवृद्ध्यर्थं शरीर आरोग्यदापल सिद्ध्यर्थं धनकनक वस्तवाः पुत्रपौत्राभिवृद्ध्यर्थं श्री वल्लीदेव सेना समेत श्री सुब्रह्मण्य स्वामी देवता दिव्यानुग्रह कटाक्ष योग्यदापल सिद्ध्यर्थं समस्त सर्पदोष परिहार सिद्ध्यर्थं समस्त नागदोष परिहार सिद्ध्यर्थं यजमानस्य हस्तेन प्रतिष्ठा प्रतिमारूपेण ध्यानावाहनादि षोडशोपचार सहित पूजाञ्च करिष्यामः। अस्मत् श्री गुरुभ्यो नमो नमः। भगवद्बुद्धवरारा శ్రీ వైదిక ధర్మపీఠం యొక్క ఆధ్వర్యంలో అనేక మంది భక్తులు అనేక కామ్యార్థమై ఎన్నో నాగప్రతిష్టలు చేసి ఆచరించి ఉన్నారు. ప్రతిష్ఠించిన విగ్రహాలన్నీ అలా వదిలివేయకుండా భక్తుల యొక్క కోరిక మేర ప్రతినిత్యం దీపారాధన నైవేద్యం అనేది ఖచ్చితంగా ఉంటుంది. అదేవిధంగా ఈరోజు మనకి పురస్కరించుకొని జూన్ 30వ తేదీ తెల్లవారుజామున పౌర్ణమి ఉన్నది, తర్వాత పాఠ్యమి, ఈరోజు మంగళవారం. ప్రతిష్టాపన విగ్రహాలన్నిటికీ కూడా భక్తుల యొక్క కోరిక మేర ప్రతిష్ఠించిన విగ్రహాలకి పూజాది కార్యక్రమాలు నిర్వహించడం జరుగుతున్నది. ఆ వీడియో కూడా ఈ కంటిన్యూషన్లో ఉంటుంది. అదేవిధంగా కార్యక్రమం ఈ యొక్క నాగశిలా విగ్రహ ప్రతిష్టాపన కార్యక్రమం నిర్వహించిన ప్రతి ఒక్కరికి కూడా ఆ సర్పానుగ్రహం ద్వారా ఎంతో మంచి చేకూరాలని కోరుతూ, ఎవరైనా సరే మంగళవారం పూజలకు రుసుములు కట్టినట్లయితే, మీ గోత్రనామాలు రానట్లయితే మాత్రం ఖచ్చితంగా మాకు వాట్సాప్లో మెసేజ్ చేయండి. దాని ప్రకారంగా ఈసారి చెప్పడానికి ప్రయత్నిస్తాను. అందరికీ సర్పానుగ్రహం ద్వారా ఎంతో మంచి చేకూరాలని కోరుకుంటూ, స్వస్తి ప్రజాభ్య పరిపాలయంతాం న్యాయేన మార్గేణ మహీం మహీషాః గోబ్రాహ్మణేభ్యः శుభమస్తు నిత్యం. లోకా సమస్తా సుఖినో భవంతు. హరి ఓం తత్సత్.